न्त्वा निधिपति सो ममा प्रणो यच्छत्वर्यमा प्रपूषा प्रसरस्पति प्रवाग्ी ददातु नः अर्जमानं बृहस्पतिमिन्द्रं दाना दानायचोदया वाचं विष्णुसरस्पतिवितार वाजिनम् अवकान सरस्पाति पाजे ए भर्जनी एवति वस्तु धिया वासु ओम ऋषानो रुक्म उर्प्याद्यद्यो दुर्मर्षमायुश्रीए रूचानह अग्निर अमृतो अभवद्वयो नक्तोषा सा समानसा विरू उपे धापये एते सुमेकज्ञीची द्यावा क्षामा आ रुक्मो अन्तर्विभ आदिदेवा अग्निन्धा आरयद्रविनोदाः विश्वा आरूपा निप्रतिमुञ्चति कविः प्रासा आवीद्भद्रं द्विबते चतुष्पते विना कामक्षत्सवितावरेण्यो नु प्रयानामुषसो विरा आजति गरुत्मा आगुस्त्रिवृत्ते शिराः पक्षौ स्तोमा आत्माच्छन्दा गुस्यङ्गा उगुंषि नाम सा मा ते तनूर्वा आम देव्यं यज्ञायज्ञयं बुच्छन्धिष्ण्या आश्यपाः सुपर्णसि गरुत्मान् गर् गरुत्मान् दिवं गर्च्छ पत विष्णोः क्रमो असि सपत्नः गा आयत्र छन्द आरो ओः

शिशो नो विक्रामस्वा अक्रन्ददग्निस्तनयन्निवद्यौक्षा मारेहद्विरुधः समञ्जन् सद्यो जज्ञानोभिः मिथ्योऽख्यदारो दासीभानुना अग्ने एभ्या वर्तन्नभिमानिवर्तस्पायुषावर्चा सा प्रजया एना संज्ञा मेधया आ रय्यापोषे एना अग्ने ए अङ्गिरः शतन्ते ए सन्त्वावृतः सहस्रन्त उपावृताः अधपोषश्च पुोषे एन पुनर्नो नष्टमाकृधि पुनर्नो रयिमाकृधि पुनारूर्जा निवर्तस्व पुनार, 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 पुनार इशायुषा

उदुत्तम वारुण पाशास्म त आधम विम्यमृष्टाथाया भयजमा आगसो अदीत सामम अग्रे बृहन्नुषसा आमूर्धस्था निर्जगन्वातमा सो ज्योतिषा ग अग्निर्भानुना रुषातास्पङ्ग आ जातो विश्वास॒द्मा अन्यप्राः अग् सूजिषद्वसूरन्तरिक्षसद्धोता नसतु ओमसदब्जा गोजा ऋतज बृहत् सीधत्वं मातुरस्या उपस्थे विश्वा यज्ञे पयुना आनि विद्वान् मैनान्तपासामार्चिषाभिषो ओचिरन्तरस्याज्ञो शुक्रजो ओतिर्विभा आहि अन्तरज्ञे रुचात्वमुखा या सदा नेस्वे तस्यास्त्वज्ञो हरा सातपञ्चाता वेद शिवो भावा शिवो भूत्वा मह्यामग्ने अथो असीद शिवस्त्वं शिवाः कृत्वा दिशः सर्वास्मं योनिमिहासादः दिवस्परिप्रथमं जज्ञे अग्निरस्मद्वितीयं परि जातवे एदाः तृतीयमप्सूनृमणा अजस्रमिन्धा आन एनं जरति स्पधीः विद्मा ते ए अग्ने त्रेधा त्रयाणि विद्मा ते पुरुत्रा विद्मा ते नामा परमङ्गुहा यद्विद्मातमुत्संयता आ जगन्धा समुद्रे त्वा आमना अ अप्सन्तन् रुचक्षा आ, आ दिवो अग्न ऊधन् तृतीये ए त्वा रचासितस्थिवाग्नो सामपामुपस्थे ए महिषा आवर्धन् अक्रन्ददग्निस्तनयन्निवजौ क्षा मारेहद्विरुधः समञ्जन् सद्यो जज्ञानोभिः मिद्धोऽक्षदारो भानुना आभात्यन्तः श्रीनामोदारो धरुणो औरयीनां मानीषानां प्रार्पा न मा गोपाः

विजर्ति धूममा ऋषंभरिभ्रदुच्छुक्रेण शोचिशाद्यामिनक्षन् दृशानो रुक्म ऊर्जाौर्दुर्मर्शमायुश्रियेचानः अग्निरमृतो अभवद्भयो अभिर्यते एनद्यौ रजानयत्सुरेता आह यस्ते ए अद्य कृणवद्भद्रशोचे पूपन्ते एव घृतवन्तमग्ने प्रतन्नाय या प्रदर्म्भस्यो अच्छा भी सुमन्द्र देव भक्तय या विष्ठा आत्मभाजसो श्लावसेश्वर न उक्ता प्रियो अग्नाभावात्युजाते न भीना ददु जनित्वे हि यजामाना अनुद्युन

बृहद्भिर्भानुभिर्वा सन्वाहि ज्ञ स्तन्वा प्रजाः अक्रन्ददग्निस्तनयन्निवज्रौक्षमारेहद्विरुधः स मञ्जन् सद्यो जज्ञानोभिः मिथो अक्षदारोदासी भानुना आभात्यन्तः प्रायमग्निर्भारतृणेत्सूर्यो नरे चाते बृहद्वाह अभिय पूर्वृता नुतस्थौ देदा दैव्यो अतिथिशिपूना आपो देवी प्रति गृहत वत्स्मे तत्ने क्रूनध्वग्नो सुरभा उ लोके तस्म एनमताजनायुपनेमाते पुुत्र बेभृतापेनत् आप्ने सधिष्ठ वसौषाधिध्यसे गर्भे संयसेनाभो अस्यौषाधीना गर्भो वनस्पति गर्भो विश्वस्य भूतस्य अग्ने गर्भो अपामासी प्रसज्य भस्मानायोनि मपश्चा पृथ्वीवे मग्ने सग्गश्रद्य मातृभस्मन् सग्गश्रद्यमास्त्र भस्मन् ज्योतिस्मान पुनरासादह पुनरासद्य सता नमपश्चा पृथ्वीवे मग्ने सेसे ए मातिर यथोपस्ते अंतरस्य अग्गू Shibata महा पुनारूर्ज निवर्तस्व पुनार्ग्ने ईशायूषा पुनर्नस्पाग्गेग्गू सहा। हसः सहराय्या निवर्तस्व अग्ने पिनवस्पधाराया विस्पक्षनिया विश्वदस्परे

पुनस्वादीयाुद्रवसा वस्ंधताब्र्मा नो वो वसुनीत जिघ्न धृते नं तन्वर्धय स्व सत्यासुच मन का स्वापेतविएतविच सर्पता तो येत्रुरा ये छ नुता आदात जमो वसनं उप्रृचिता अक्रं निमं पितरो लोकमस्मै सूदनामसिका मधरा नमज्ञेका मधरा नमभुजाद अग्नेभस्मा अस्त अग्नेश पुरे शमसे चितस्थपरिचिता उर्ध्वचितस्थायत्वम अयज्ञो अग्निर्यस्मिन् सोममिन्द्रस्तुतं दधे जठरे एवावशानः सहस्रियम्बाजमत्यन्नसप्तिज्ञोधसवान्संस्तु ओयसे जातवेदः अग्नेयत्ते एविवर्चः पृथिव्यां यदोषाधिष्पप् जत्रा क्षर्वा आदत् सभानो नृचक्षा आग्ने दिवो अर्नम्चा आजिग्छा देवा उजिषेदिष्णुआचनेरस्ता सूर्यस्यावस्ताअुपतिषंत आ

परिचिता सितया देवतायाङ्गिरस्पद्ध्रुवासे एदा, लोकं ब्रूणच्छिद्रं पृणाथो असीदध्रुवा त्वम् इन्द्राग्नेत्वा बृहस्पते रस्मिन् यो ना अशेषदन् ता अस्त्य सुदातो जनमं देवानाम विश्वस्त्रिष्वरो चने दिवाहम इंद्रम विष्वा अभिवृद्धं समुद्रप्याजसंगीराह रथेता मग्गो रथे नाम बजा न गो सत्पतिम संकल्पेथा गो संप्रेजोरो चिष्ठनो सुमनस्यमा अनु

शिवाः कृत्वा दिश सर्वास्मं योनिमिहासादः भवा तन्नः समानसौ सचे एतसा अरेपसौ मा जज्ञो हि ज्ञसिष्टं मा जज्ञपातिं जातवेतसौ शिवो भवतमज्जनाः मातेव पुत्रं पृथिवीपुरीश्चमग्निग्स्पेजो ना अभ रुखा श्वैद्देवैरुभिः संविधानः प्रजापातिर्विश्वकर्मा विमुञ्चतया असुन् पन्तमयानमुच्छस्येन असुन अन्यमस्मदिच्छसाता इत्यानमो ओ देवि निरृते तुभ्यमस्तु नमस्ते निरुते दिग्मते जो यस्मयं विच्रुता बंधमेतम यमेन त्वं यम्यासं विदानोत्तमेना के अधेरो हयेनम यस्या आस्ते घोर आसन जुहोम येशां बंधाना अमवसर्जानाया यां त्वाचनो भूमिरिति प्रमंदा ते निरोधिं त्वाहं परिवेद यस्ते ए देवि निर्वृतिरापबन्धपाशम् इ्रीवास्वाभिच्रुत्यं तन्ते विश्यां जायोषो न मध्या तथैतं पितुमध्यिप्रसूतः न मो भूत्यञ येदं चकारा निवेशा नः विश्वा आरूपाभिजिष्टे सचि एभिः देव एव सविता सत्यधर्मेन्द्रौ न तस्थौ समरे पाचीनां सीरा आ कवयो ओ युगावि तन्वते दे पृथाकु धीरा देवेषु सुम्नया योनक्तसीराभिजुगातानुभं कृते यो नौ उभपतेह बीजम् गिराज सृष्टि सभारा असन्नो नौने ते जाए सुन्दर पक्वमेजा तू सुनाए गोष्ठों पाला विक्रोषण दो भूमि गोष्णं की नाशा बाहे सुना असीरा हविशा तोषा माना सुबिपाला ओषा धी

लाङ्गालम्पवे एरवत्सु सेव सोमपित्सारु तदत्वापति कामविं प्रभ्रव्यं च पे वारीं प्रस्तावद्रथवाहानं कामदुघे वरुणाय च प्रजाभ्य ओषाधेभ्यः विमुच्यध्वनया दजान अगन्मतम पारमशोतिराम सजूरब्दो अजूरुषाणी सजोषा सजूर सा अश्विनादु शूर एतेशेन सजूर्व एते सजूर ईश्वा नर इलाजा घृतेन स्वाहा हरी ओम